नमः श्री यतिराजाय विवेकानंदसूरये सच्चित्सुखस्वरूपाय स्वामिनेतापहारिणे। श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतां वंदे गुरु परंपरां। पदवाक्य प्रमाण पारावारीणां अस्मद् विद्या गुरुं पंडित प्रवरान श्री पुरुषोत्तम त्रिपाठी गुरुचरणान साष्टांगं प्रणिपत्य अस्माकं सर्वेषां पूज्यान नितांत निर्मल स्वांता स्वांतः अन स्वांतः करणान स्वामी चरणान प्रणम्य अद्यतनं व्याख्यानम् आरभ्यते। सिद्धांत कौमुद्यां श्रीमता भट्टोजिदीक्षितेन लणसूत्रे अकारश्च इति वाक्यं निगदितम्। छात्राः सावधानतया श्रोतव्यं। राहुल जी, राहुल जी, हाँ बोलिए। हाँ, सावधानतया श्रोतव्यं। हाँ हाँ गुरु जी, प्रायः अयं प्रश्नः पृच्छ्यते सर्वत्र साक्षात्कारेषु, नूनं पृच्छ्यते। ठीक है गुरु जी। लणसूत्रे अकारश्च इति वाक्यं निगदितं श्रीमता भट्टोजी दीक्षितेन सिद्धांत कौमुद्यां। अस्मिन् वाक्ये एषां अन्त्या इतः इत्यस्मात् वाक्यात् इतिति पदम् अनुवर्त्य प्रथमैकवचनान्ततया विपरिणमय्य लणसूत्रे अकारश्च इत्यस्मिन् वाक्ये सम्बध्यते। तेन लणसूत्रे अकारः इत् इति वाक्यस्वरूपं संजातम्। अर्थश्चास्य वाक्यस्य लणसूत्रघटकः अकारः इति संज्ञको भवति, यतो हि लणसूत्रे इति सप्तम्यन्तं पदं घटकत्वं सप्तम्याः अर्थः एवञ्च लणसूत्र घटक इति लणसूत्रे इत्यस्य अर्थः जातः। तस्य अभेदसम्बन्धेन अकारे अन्वयः एवञ्च लणसूत्रघटकः अकारः इद् अस्ति इति वाक्यस्य अर्थः जातः। इदं वाक्यं किमर्थं दीक्षितैः अङ्गी उक्तं तर्हि उच्यते, र प्रत्याहार साधनाय। र प्रत्याहार साधनाय लणसूत्रे अकारश्च इत्यनेन वाक्येन लणसूत्रघटकः अकारः इद्भवति इति बोधयितुं दीक्षितः अधः वाक्यं उक्तवान्। अधुना भवतां प्रश्नः स्यात्, कथं रप्रत्यहारः स्वीकरणीयः, केन प्रकारेण च रप्रत्यहारः स्वीकरणीयः।
इति आदौ प्रश्नद्वयम् तर्हि उच्यते सवर्ण संज्ञा विधायकं सूत्रं वर्तते तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रम् अनेन च सूत्रेण यस्य वर्णद्वयस्य आस्य प्रयत्नौ तुल्यौ भवतः तस्य वर्णद्वयस्य सवर्णसंज्ञा विधीयते यथा ककार खकारयोः सवर्णसंज्ञा भवति कंठरूपस् कंठरूपोच्चारणस्थानत्वात् एवञ्च स्पृष्टं प्रयत्नं स्पर्शानां इत्युक्त्या उभयोः वर्णयोः स्पृष्ट प्रयत्नत्वात् ककार खकारयोः मिथः सवर्णसंज्ञा भवति अस्यां स्थितौ तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रेण ऋकार लृकारयोः परस्परं सवर्णसंज्ञा न प्राप्नोति कथं ऋकारस्य उच्चारणस्थानं वर्तते ऋटुरसानां दन्ताः इति वचनात् दन्तः लृकार ऋटुरसानां मूर्धा इति वचनात् ऋकारस्य उच्चारणस्थानं मूर्धा ऋतुलसानां दन्ताः इति वचनात् लृकारस्य उच्चारणस्थानं दन्तः एवञ्च ऋकारस्य उच्चारणस्थानं मूर्धा वर्तते लृकारस्य उच्चारणस्थानं दन्तः वर्तते अतः ऋकार लृकारयोः विवृत रूपाभ्यंतर प्रयत्न साम्येपि उच्चारण स्थान भेदात् तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्ण संज्ञा न प्राप्नोति अधुना ऋकार लृकारयोः सवर्ण संज्ञा स्वीकर्तव्या वर्तते विधातव्या वर्तते किमर्थं होत्री लृकारः अत्र अकः सवर्णे दीर्घः इति सूत्रेण सवर्ण दीर्घ विधानाय ऋकार लृकारयोः परस्परं सवर्ण संज्ञा अपेक्षते सवर्ण संज्ञा विधायकेन सूत्रेण तु ऋकार लृकारयोः सवर्ण संज्ञा न सिध्यति अतः तदर्थं कश्चन यत्नः विधातव्यः इति धिया ऋकार लृकारयोः परस्परं सवर्ण संज्ञां विदधातुं वार्तिकृतोक्तं वार्तिकं रीलरी वर्णयोर मिथस्सावर्ण्यं वाच्यं इति वार्तिकम् अनेन च वार्तिकेन विशिष्य लृकार लृकारयोः सवर्ण संज्ञा विहिता अत्र उच्चारण स्थानं आभ्यंतर प्रयत्न साम्यं च उच्चारण स्थान साम्यं आभ्यंतर प्रयत्न साम्यं च न विवक्षितम् साक्षात् रीलरी वर्णयोर मिथस्सावर्ण्यं वाच्यम् इति वार्तिक वचनादेव ऋकार लृकारयोः परस्परं सवर्ण संज्ञा भवति सवर्ण संज्ञायां जातायां ऋकारेण लृकारस्यापि ग्रहणात् होत्रीकारः होत्री लृकार इति स्थिते अकपदबोध्यः ऋकारः तस्मात् सवर्णाच पदबोध्यः लृकारः भवति अतः होत्रीकारः
इत्यत्र सवर्ण दीर्घ सिद्ध्यति ऋकारेण लृकारस्यापि ग्रहणात्। किंतु ऋकारेण लृकारस्य ग्रहणं स्यात् तदा पुरनरपरः इति सूत्र घटक उपद बोध्य ऋकारेण लृकारस्यापि ग्रहणात्। ऋकार पद बोध्यस्य स्थाने जायमानः अणरपरः भवति इत्यस्यैव अर्थस्य पुरनरपरः इति शास्त्रेण बोधितत्वात् यथा ऋकारस्य स्थाने जायमानस्य अणः रपरत्वं भवति तदवत् लृकारस्य स्थाने जायमानस्य अणः अपि रपरत्वं स्यात्। रीपद बोध्यत्वस्य ऋकार लृकारयोः अविशेषात्। तथा च यथा कृष्णर्धिः इत्यत्र पुरनरपरः इति शास्त्रेण रपरत्वं विधीयते तद्वदेव तवल्कारः इत्यादावपि तव लृकार इति स्थिते आद्गुणः इति सूत्रेण गुणकर्तव्यतायां उरणरपरः इति सूत्रेण रपरत्वविधानं क्रियेत तथा च तवल्कारः उपालकारीयति प्रालकारीयति इत्यादौ रपरत्वमेव स्यात्। इष्टञ्च अत्र लपरत्वं तन्न सिध्यति। अतः लपरत्व साधनाय रपरत्व वारणाय तुल्यास्य प्रयत्नम् इति सूत्रभाष्ये भगवता भाष्यकृता लपरत्वं वक्ष्यामि इति वाक्यं निगदितम्। अनेन च वाक्येन लपरत्वं भगवतः भाष्यकारस्य साधनीयं वर्तते रपरत्वं च वारणीयम् अस्ति। किन्तु लपरत्वं वक्ष्यामि इति वाक्यस्य कृत्स्नेऽपि भाष्ये अदर्शनात् लपरत्वं वक्ष्यामि इति वाक्यं रप्रत्यहाररूपेण व्याख्यास्यामि इति कैयटाचार्यः व्याख्यानञ्च कैयटाचार्याणां रप्रत्यहाराश्रयणरूपम्। कथम् अयं रप्रत्यहारः साध्यते? तर्हि उच्यते लणसूत्रघटकस्याकारस्य अनुनासिकत्वम् अभ्युपगम्य उपदेशे जनुनासिक इति सूत्रेण तस्य इत्संज्ञाञ्च विधाय आदिरन्त्येन सहेता इति सूत्रे इतपदग्रहणसामर्थ्यात् अनन्त्येनापि इत्संज्ञकेन अकारेण सह उच्चार्यमाणः रेफः उरनरपरः इति सूत्रघटकः रेफः ऋकारलृकारयोः बोधकः भविष्यति। एवञ्च लणसूत्रघटकम् अकारमादाय रप्रत्यहारः साधनीयः। अनेन च रप्रत्यहारेण ऋकारलृकारौ द्वौ वर्णौ बोध्येते। एवञ्च गुरुजी
हाँ विकार लिखा रहे हो बा रका लेप हा लकार आयो पुत्र पुराण डापर इतत राप प्रत्याहार यहा स्वीकृत सह राप प्रत्याहार ना कायो हो हाँ रेप आयो हो हाँ हाँ आप कह रहे थे रिकार लिखा रहे क्षंतव्य वशात निर्गतम तरी उरन रपरहा इति सूत्र घटक रेफ शब्देना र शब्देना रेफ लकारयो हो उभयो हो ग्रहणात आंतरतम्यात रिकारस्य स्थाने जायमानस्य अनः रपरत्वं लिकारस्य स्थाने जायमानस्य अनः लपरत्वञ्च भविष्यति तथा च कृष्णार्धि इत्यत्र आंतरतम्यात् स्थानकृत आंतरतम्यात् रिकारस्य स्थाने जायमानस्य गुणसंज्ञकस्य अकारस्य रपरत्वमेव तवल्कारः इत्यत्र स्थानकृत आंतर्यात् लृकारस्य स्थाने जायमानस्य अणः लपरत्वमेव भविष्यति तथा च इष्टं कृष्णार्धि तवल्कारः प्रालकारीयति उपालकारीयति इत्येते प्रयोगाः सिद्ध्यन्ति एवञ्च लणसूत्रस्थावरणस्यानुनासिकत्वं स्वीकुर्वद्भिः कैयटमतानुयायिभिः भट्टोजिदीक्षितादिप्रभृतिभिराचार्यैः रप्रत्यहारः अङ्गीक्रियते किन्तु नागेशभट्टः रप्रत्यहारं नैव स्वीकरोति नागेशभट्टस्य अयम् अभिप्रायः लणसूत्रस्थावरणस्य अनुनासिकत्वं प्रतिज्ञाय तस्य उपदेशे जनुनासिक इति सूत्रेण इति संज्ञाञ्च विधाय यदि रप्रत्यहारः अङ्गीक्रियेत तथा सति रत्वावच्छेदेन सर्वत्र अष्टाध्याय्यां रेफपदेन रेफलकारयोः उभयोः ग्रहणं स्यात् अस्यांच स्थितौ रेफान्तस्य लान्तस्य च उपधाभूतस्य अकारस्य स्थाने वृद्धि स्यात् इत्यर्थके अतोल्द्रान्तस्य इति सूत्रे लकारोच्चारणस्य वैयर्थ्यापत्तिः तथा हि अतोल्द्रान्तस्य इति सूत्रे ल्रान्तस्य अतः वृद्धि स्यात् अयमर्थः विवक्षितः किन्तु लकारोच्चारणम् अन्तरेणापि रेफपदेनैव रेफलकारयोः उभयोः बोधसम्भवात् रान्तस्य लान्तस्य च अतः स्थाने वृद्धि स्यात् अस्य अर्थस्य सिद्धत्वात् लान्तस्य अतः स्थाने वृद्धिविधानार्थम् अतोल्रान्तस्य इति सूत्रे कृतं लकारोच्चारणं भगवतः पाणिनेः व्यर्थं स्यात् तदेव व्यर्थीभूय ज्ञापयति लणसूत्रस्थावरणस्यानुनासिकत्वम् अप्रामाणिकमेव अतः लणसूत्रस्थावरणम् अनुनासिकत्वेन प्रतिज्ञाय रप्रत्यहारः साधयितुं न शक्यते तर्हि इदानीं प्रश्नः स्यात्
यदि र प्रत्याहारः न साध्यते चेत् तवल्कारः उपाल्कारीयति प्राल्कारीयति इत्यादौ नागेशमते दोषः कथं वार्यते तर्हि नागेशः वदति लपरत्वं वक्ष्यामि इत्यस्मिन् भाष्यवाक्ये वचपदस्वारस्य पुरनरपरः लपरश्च इति न्यास्ये एव भगवतः भाष्यकारस्य तात्पर्यं वर्तते वक्ष्यामि इत्यत्र वच धातु वर्तते वच परिभाषणे धातु वर्तते तर्हि लपरत्वं वक्ष्यामि इत्यत्र वच धातोः प्रयोगः भाष्यकारैः कृतो वर्तते अतः वचपद प्रयोगेन पुरनरपरः लपरश्च इति न्यास्ये एव भाष्यकारस्य तात्पर्यम् अवसीयते तथा च अत्रापि पूर्वोक्तरीत्या आन्तरतम्यात् ऋकारस्य स्थाने जायमानस्य अणः रपरत्वं लृकारस्य स्थाने जायमानस्य अणः लपरत्वं च भविष्यति अतः अर प्रत्याहारः नैव स्वीकर्तव्यः तर्हि इदानीं द्वौ पक्षौ समागतौ कैयट मतानुयायी पक्षः नागेश पक्षश्च कैयट मतानुयायी पक्षे र प्रत्याहारः स्वीक्रियते नागेश पक्षे नागेश मतानुयायी पक्षे च र प्रत्याहारः न स्वीक्रियते ये कैयट मतानुयायिनः ते प्राचीनाः ये नागेश मतानुयायिनः ते नवीनाः अधुना कैयट मतानुयायिनः प्राचीनाः वदन्ति यत् र प्रत्याहार स्वीकारेपि अतोल्रान्तस्य इति सूत्रघटक लकारोच्चारणस्य वैयर्थ्यं न वर्तते यतो हि लकारोच्चारणेन र प्रत्याहारस्य अनित्यत्वं कल्पयिष्यते सन्ति अनित्यत्व कल्पनस्य भूयांसि प्रयोजनानि तथा हि र प्रत्याहारस्य अनित्यत्वे रसाभ्याम्णोणः समानपदे इति सूत्रे रेफपदेन रेफलकारयोः उभयोः ग्रहणं न भविष्यति यदि र प्रत्याहारः नित्यः स्यात् तर्हि रेफत्वावच्छेदेन रेफपदेन रेफलकारयोः उभयोः ग्रहणात् रसाभ्याम्णोणः समानपदे इति सूत्रेऽपि रेफपदेन रेफलकारयोः ग्रहणात् रेफलकारशकारान्यतम वर्णाव्यवहितोत्तरत्वविशिष्टस्य अडादिकर्तृकव्यवधानविशिष्टस्य समानपदस्थस्य नस्य णः स्यात् अयमेव अर्थः अट् उप वाङ्मुं व्यवायेऽपि इति सूत्रस्य स्यात् तथा च कमलानाम् इत्यत्र णत्वापत्तिरूपः दोषः स्यात् यतो हि रेफपदबोध्यः अत्र लकारः तदव्यवहितोत्तरत्वविशिष्टः अडादिकर्तृकव्यवधानविशिष्टः समानपदस्थः नकारः वर्तते तस्य स्थाने णत्वापत्ति स्यात् एवमेव रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेपि रेफपदेन रेफलकारयोः उभयोः ग्रहणं स्यात् तदा
यथा रेफात् परस्य निष्ठा तस्य नः भवति तदवत् लात् परस्य निष्ठा तस्य नः स्यात् एवञ्च प्रफुल्लतम् इत्यत्रापि रदाभ्याम निष्ठातो नः पूर्वस्य चतः इति सूत्रेण नत्वापत्तिः एवमेव वनोरच रात्सस्य इत्यादावपि रेफलका रेफपदेन रेफलकारयोः उभयोः ग्रहणे सति वनोरच इति सूत्रेण वन्नन्तात् प्रातिपदिकात् स्त्रीत्वविवक्षायां नीप् रश्च अन्तादेशः विधीयते तर्हि यथा नीपसंयोगशिष्टः शिष्टः रेफान्तादेशः भवति तदवत् कदाचित् नीपसंयोगशिष्टः लान्तादेशः अपि स्यात् एवञ्च धीवरी अतिधीवरी इत्यादौ अनिष्टप्रयोगापत्तिः यदा रप्रत्यहारस्य अनित्यत्वं कल्प्यते तर्हि अनित्यत्वं इत्यस्य आशयः इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः तदानीं तु उरणरपरः इति सूत्रे रेफपदेन रप्रत्यहारस्य ग्रहणं भविष्यति रसाभ्याम् णोणः समानपदे रदाभ्याम् निष्ठातो नः रात्सस्य वनोरच इत्यादिषु अनिष्टेषु सूत्रेषु रेफपदेन रप्रत्यहारस्य ग्रहणं न भविष्यति तथा च तत्तत् अनिष्टप्रयोगानाम् आपत्तिः न वर्तते अतः अतोल्रान्तस्य इति सूत्रे लकारोच्चारणेन रप्रत्यहारस्य अनित्यत्वमेव कल्पनीयम् न तु लणसूत्रस्थावरणस्य अनुनासिकत्वम् तदुपरि नवीनाः वदन्ति यत् रप्रत्यहारो अनित्यः इति वदतः भवतां प्राचीनाचार्याणां कः अभिप्रायः पञ्चधा अभिप्रायः भवितुमर्हति भवतां रेफशब्दो अनित्यः प्रथमः अभिप्रायः रेफनिष्ठा शक्तिरनित्या इति द्वितीयः अभिप्रायः रेफपदजन्य बोधो अनित्यः इति तृतीयः अभिप्रायः रेफपदार्थः अनित्यः इति चतुर्थः अभिप्रायः तात्पर्यम् अनित्यं रेफपदं न सर्वत्र रेफलकारोभयविषयकबोधतात्पर्येणोच्चरितम् इति तात्पर्यम् अनित्यम् इति पञ्चमः अभिप्रायः रप्रत्यहारो अनित्यः इत्यस्य अस्मदुक्ताः अभिप्रायाः भवतां स्युः तर्हि तेषु अभिप्रायेषु रेफशब्दो अनित्यः इति वक्तुं न शक्यते रेफपदार्थः अनित्यः इत्यपि वक्तुं न शक्यते रेफनिष्ठा शक्तिरनित्या इत्यपि वक्तुं न शक्यते
यतो ही वैयाकरण निकाये शब्दार्थ संबंधानां नित्यत्वं स्वीकृतं वर्तते तथा ही पस्पशायां सिद्धे शब्दार्थ संबंधे इति वार्तिकेन शब्दस्य शब्दार्थस्य शब्दार्थयोर मध्ये विद्यमानायाः शक्तिरूप शक्तेश्च नित्यत्वं वार्तिककारैः प्रतिपादितं वर्तते। अतः सिद्धे शब्दार्थ संबंधे इति वार्तिक प्रमाणात् शब्दस्य अर्थस्य शब्दार्थयोर मध्ये विद्यमानस्य शक्ति रूप संबंधस्य च अनित्यत्वं भवद्भिः कल्पयितुं न शक्यते। अनुदित सूत्रे भाष्येपि अणग्रहणं अपरिपहाष्यम्। आकृति ग्रहणात् सिद्धम् वाक्यपदीयेपि नित्याः शब्दार्थ संबंधा समाम्नाताः महर्षिभिः सूत्राणां सानुतंत्राणां भाष्याणां च प्रणेत्रिभिः इत्यनया कारिकया भर्तृहरिणापि शब्दार्थयोः शब्दार्थनिष्ठ शक्तिरूप संबंधस्य च नित्यत्वं बोधितमेव। अतः भाष्यवार्तिक सूत्र प्रमाणत्वात् शब्दस्य अर्थस्य शब्दार्थयोर मध्ये विद्यमानस्य शक्तिरूप संबंधस्य वा अनित्यत्वं भवद्भिः कल्पयितुं न शक्यते। अधुना बोधो अनित्यः तात्पर्यम् अनित्यम् इति तात्पर्यद्वयम् अवशिष्टम् तस्य अनित्यत्वं भवद्भिः वक्तुं शक्यते। बोधः इत्युक्ते ज्ञानम्। ज्ञानम् द्विक्षणावस्थायी भवति। प्रथम क्षणे ज्ञानम् उत्पद्यते, द्वितीय क्षणे तिष्ठति, तृतीय क्षणे च स्वविषयकं संस्कारं जनयित्वा विनश्यति। अतः तस्य अनित्यत्वम् अस्ति। तात्पर्यस्यापि अनित्यत्वं भवद्भिः कल्पयितुं शक्यते, यतो हि तात्पर्यं नाम वक्तुरिच्छा हि तात्पर्यम्। तर्हि वक्तुरिच्छा रूपस्य तात्पर्यस्य अनित्यत्वम् अस्माभिरपि स्वीक्रियते। किन्तु इदम् अनित्यत्वम् अतोल्रान्तस्य इति सूत्रघटक लकारोच्चारणम् अन्तरेणापि अनित्यत्वं वर्तते अनुभवसिद्धत्वा। तदर्थम् अतोल्रान्तस्य इति सूत्रे लकारोच्चारणं न कर्तव्यम् अनित्यत्वबोधनाय। अधुना लकारोच्चारणं मास्तु, तदापि बोधस्य अनित्यत्वं तात्पर्यस्य अनित्यत्वं अस्माभिः अंगीक्रियते एव। केवलं ईश्वरस्य ज्ञानं, ईश्वरस्य इच्छा, ईश्वरस्य कृतिः एते पदार्था एव नित्याः। अस्माकं बोधः, अस्माकं इच्छा, अस्माकं कृतिश्च अनित्या वर्तते। अतः बोधस्य अथ च तात्पर्यरूपायाः इच्छायाः अनित्यत्वबोधनाय अतोल्रान्तस्य इति सूत्रे
लकारोच्चारणस्य वैयर्थ्यम् एव वर्तते। लकारोच्चारणं विनापि एतेषां अनित्यत्वम् अस्माभिः कल्पयितुं शक्यते। अयम् आशयः ज्ञापकं तदेव वरं यत् स्वांसे चारितार्थ्यं वचनसिद्धि फलमन्यत्। तर्हि रप्रत्यहारानित्यत्वस्य फलानि भवद्भिः बहुधा प्रदर्शितानि, अतः फलं वर्तते। लकारोच्चारणेन रप्रत्यहारो अनित्यः इति वचनमपि साधयितुं शक्यते, किन्तु ज्ञापकस्य लकारोच्चारणस्य स्वांसे चारितार्थ्यं नास्ति। यत्र किञ्चित् ज्ञाप्यते तत्र एतैः त्रिभिरेव भाव्यम्। ज्ञाप्यं ज्ञापकं स्वांसे चारितार्थ्यञ्च, ज्ञाप्यं ज्ञाप्यफलं स्वांसे चारितार्थ्यञ्च। तर्हि ज्ञाप्यं रप्रत्यहारो अनित्यः इति वचनरूपं ज्ञाप्यं वर्तते। ज्ञाप्यफलं कमलानां प्रफुल्लं इत्यादौ अणत्वं न स्यात् नत्वं न स्यात् इति ज्ञाप्यफलमपि अस्ति, किन्तु रप्रत्यहारो अनित्यः इत्यस्य वचनस्य यद् ज्ञापकं वर्तते अतोल्रान्तस्य इति सूत्रे लकारोच्चारणं, तस्य स्वांसे चारितार्थ्यं नास्ति। यतो हि लकारोच्चारणं विनापि दर्शनान्तरीये न्यायदर्शने ज्ञानस्य अनित्यत्वं स्वीकृतम् एव वर्तते। अस्मदादिच्छायाः अनित्यत्वञ्च स्वीकृतमेव वर्तते। तत्र तु लकारोच्चारणं नास्ति, केनचित् ज्ञापकेन अनयोः अनित्यत्वं न बोध्यते, अपि तु अनयोः अनित्यत्वं अनुभवरूपप्रमाणसिद्धं वर्तते। कदाचित् अस्माकम् इच्छा भवति अहं काशीं गमिष्यामि, पुनः कारणविशेष समुद्भवे सति वयं न गच्छामः काशीं, तर्हि इच्छा समाप्ता। किञ्च फलप्राप्त्यनन्तरं सर्वाः अपि इच्छाः समाप्ताः भवन्ति। जलपानेच्छा भवतां वर्तते, पर्याप्तं जलं यदि पीयते चेत् इच्छा अवतिष्ठते नश्यति वा? राहुल जी, इच्छा नश्यते, नश्यति। अतः इच्छायाः अनित्यत्वं अनुभवरूपप्रमाणेन सिद्धम्। ज्ञानं त्रिभ्यः वर्षेभ्यः प्राक् अस्माभिः यदधीतं यज्ञातं तत् इदानीं विस्मर्तुं शक्यते। बहुधा एवं भवति, अस्माकं स्मरणपथि ते विषयाः नागच्छन्ति। कथं? तद्विषयकं यज्ज्ञानमासीत् तज्ज्ञानं नष्टम्। अतः लकारोच्चारणं विनापि ज्ञानेच्छयोः अनित्यत्वं वक्तुं शक्यते, तदर्थं लकारोच्चारणं न कर्तव्यम्। इदानीं प्राचीनानां पक्षतः कश्चन मध्यस्थः वदति यत् भवद्भिः वैयाकरणनयेन शब्दस्य नित्यत्वं प्रतिपादितम्, किन्तु दर्शनान्तरीये सिद्धान्ते न्यायसिद्धान्ते शब्दस्य नित्यत्वं न वर्तते, शब्दः अनित्य एव। तर्हि तन्मते शब्दः अनित्यः, शक्तिरपि अनित्या वर्तते। यतो हि ईश्वर इच्छारूपा या शक्ति तस्याः नित्यत्वेपि अस्मदादिच्छारूपा या शक्ति सा तु अनित्या एव वर्तते।
यथा ईश्वर इच्छा रूपा शक्ति ही नैयायिकैः ही अंगीक्रियते तदवत् कश्चन पिता स्वपुत्रस्य संज्ञां करोति नरेन्द्र इति तर्हि पितुः इच्छा वर्तते मदुच्चरितः नरेन्द्र शब्दः अस्मत् पुत्रं बोधयेत् तर्हि अयं संकेतः आधुनिक संकेतः उच्यते तर्हि आधुनिक संकेते संकेत ग्रहवतां पुरुषाणां पितृरूप पुरुषेण नरेन्द्र शब्दे उच्चरिते बोधः जायते एव तत्र ईश्वरे इच्छारूपः संकेतः न वर्तते अपितु पितुः इच्छारूपः संकेतः अस्ति तर्हि अधुना आधुनिक संकेत रूपायाः इच्छायाः अनित्यत्वं वक्तुं शक्यते अतः शक्तेरपि अनित्यत्वं शब्दस्यापि अनित्यत्वं वक्तुं शक्यते यदि शब्दः नित्यः तर्हि तस्य अर्थोपि अनित्यः दृश्यते हि लोके घटपद वाच्यार्थः घटः मुद्गर प्रहारादिना विनश्यति अतः अर्थस्य अनित्यत्वमपि प्रमाणसिद्धमेव वर्तते तर्हि शब्दस्य अर्थस्य आधुनिक संकेत आधुनिके रूप संकेतस्य च अनित्यत्वं न्यायादि दर्शने स्वीकृतं वर्तते अधुना इष्टसिद्ध्यर्थं तन्मतमेव वयं स्वीकरिष्यामः तर्हि कानुपपत्तिः तदुपरि प्राचीनाः वदन्ति नवीनाः वदन्ति अस्तु यद्यपि दर्शनान्तरीय आदौ पञ्चपक्षाः उपस्थापिताः तत्र सिद्धिशब्दार्थसम्बन्धे इत्यनेन किशं किशं खण्डनं जातमस्ति रेपशब्दनिष्ठ शक्तेः अनित्यत्वं रेपशब्दः अनित्यः रेपशब्दः अनित्यः शब्दार्थयोर्विद्यमानः शक्तिरूपः सम्बन्धः अनित्यः इति त्रयाणि अवशिष्टं किं किम् आसीत् तात्पर्यम् अनित्यं पुनः बोधो अनित्यः आमां रेपो रेपोपदजन्य बोधः अनित्यः अस्तु अस्तु तर्हि अधुना प्राचीनानां पञ्चधाभिप्रायः उक्तः तेषाम् अभिप्रायाणां सिद्धिः भवति तर्हि नवीनाः वदन्ति यत् सत्यम् दर्शनान्तरीयसिद्धान्तमादाय अत्र भवद्भिः रप्रत्यहारो अनित्यः इति वचनस्य तात्पर्यम् अवधार्यते किन्तु रेफपदेन पुरनरपरः इत्यत्र तु रेफलकारयोः उभयोः बोधः अभिष्ट एव तर्हि तत्र यदि बोधः अभिष्टः तर्हि बोध्यः भवति रेफः लकारश्च बोधकः भवति पुरनरपरः इति सूत्रघटकः रेफशब्दः शब्दः शक्यः शब्दः शक्तः अर्थः शक्यः अर्थे शक्यता भवति शब्दे शक्तता भवति तर्हि यत्र उरनरपरः इति सूत्रघटकरेफपदेन रेफलकारयोः उभयोः बोधः क्रियते तत्र शक्ततावच्छेदकं किम् इति प्राचीनानां
उपरि नवीनाः प्रश्नं कुर्वन्ति, प्राचीनान् उद्दिश्य प्रश्नं कुर्वन्ति। शक्ततावच्छेदकं किम्? तर्हि शक्तवृत्तिधर्म एव शक्ततावच्छेदकं। तर्हि शक्ततावच्छेदकं किं भविष्यति प्राचीनानान्नये? रेफत्वम्। उत्तम जी। हाँ गुरुजी। शक्ततावच्छेदकं किं भविष्यति? रेफत्वम्। रेफत्वम्। तर्हि यत्र रेफर पदेन, यत्र इत्युक्ते उरनरपरः इत्यत्र रेफ पदेन प्राचीनानान्नये रेफलकारयोः उभयोः ग्रहणम् अभीष्टम्, तत्र शक्ततावच्छेदकतया रेफत्वम् अंगीकार्यम्। तदेव न, तदेव च न संभवति। कथम्? अवच्छेदकः अन्यूनानतिरिक्तवृत्तिधर्म एव अवच्छेदको भवति। अवच्छेदकः कः धर्मः भवति? यः धर्मः अन्यूनानतिरिक्तवृत्तिधर्मः। अन्यूनानतिरिक्तवृत्ति इत्यस्य अर्थः ज्ञायते? उत्तम जी। हाँ, अधिक देशे न वृत्ति, पुनः अल्प देशे अभी न वृत्ति। न्यून देशे भी अवृत्ति ही, अधिक देशे भी अवृत्ति ही। यह धर्म न्यून देशे भी न तिष्ठति, अधिक देशे भी न तिष्ठति, सैव धर्म अन्यूनानतिरिक्त वृत्ति धर्म। तरी कस्मादपेक्षया अधिक देशे न तिष्ठति? तरी शक्तता इत्यस्य कः अर्थः भवति? शक्तिः। शक्तता इत्यस्य अर्थः कः भवति? शक्तिः। शक्ति कथम्? अधुना शक्त शब्दात् शक्तता, शक्तता, तर्हि शक्त शब्दात् तस्य भावस्त्वतलौ इति सूत्रेण तल प्रत्ययः विहितः। शक्तता, तर्हि शक्त इत्यस्य अर्थः भवति। अधुना किञ्चित् क्लिष्टं क्लिष्टं भवति, एतावता ज्ञातं यत् आधुनिकसङ्केत रूप इच्छायाः शक्तेः अनित्यत्व स्वीकारेण पुनः शक्तेः अर्थस्य च अनित्यत्वं स्वीकर्तुं शक्यते इति उक्तं। ततः परं नागेशानुयायिनः किम् आक्षिपन्ति तद्विषये अधुनापि स्पष्टता नागता अस्ति, किञ्चित् क्लिष्टं जातमस्ति, किञ्चित् इतोपि सरलतया तावत्पर्यन्तम् अवगतं। पञ्चपक्ष उपस्थापितः, तत्र पक्षत्रयम् आदौ एव विघटितमस्ति, पक्षद्वयम् अवशिष्टम्, तत्र पुनः प्रश्नः संकेतरूप इच्छायाः शक्तेः अनित्यत्वात् अर्थस्य बोधस्य च अनित्यत्वं वक्तुं शक्यते इति उक्तमासीत्। ततः परं पुनः नागेशो मतानुसारिणां कः आक्षेपः अस्ति इति? आक्षेपः वर्तते, उरनरपरः सावधानतया शृण्वन्तु, अत्र क्लेशः नास्ति। उरण प्राचीनानान्नये उरणरपरः इति सूत्रघटकरेफशब्देन रेफलकारयोः उभयोः बोधः जायते न वा? आम् जायते, प्राचीनानां नये उभयोः, नवीनानां नये बोधः। प्राचीनानां नये उभयोः ग्रहणं, नवीनानां नये एकस्य, केवलं रेफस्य। अधुना नवीनानां मतं मास्तु। अस्तु, तर्हि प्राचीनानान्नये उभयोः बोधः भवति न वा? आम् भवति। तर्हि शक्यता कुत्र आगता प्राचीनानान्नये? रेफे पुनः लकारे अपि। साधु, शक्तता कुत्र आगता? शक्तता रेफत्वे। रेफे, रेफ शब्दे। हाँ, रेफ शब्दे पुनः लकार लकारे अपि। रेफे लकारे च शक्यता वर्तते। शक्यता वदन्तु, शक्यता कुत्र अस्ति? रेफे लकारे च। शक्तता कुत्र वर्तते? रेफ शब्दे, उरनरपरः इति सूत्र घटक रेफ शब्दे। उरनरपरः इति कुत्र अस्ति? सूत्र घटक रेफ शब्दे। शक्ततावच्छेदकः कः? रेफत्वम्। रेफत्वम् अथवा
स्पष्ट प्रतिपत्त्यर्थं रेफ शब्दत्वं एवं वदन्तु। रेफ शब्दत्वं, रेफ शब्दत्वं शक्ततावच्छेदकं वर्तते। रेफ शब्दत्वं तर्हि रेफ शब्दत्वं शक्ततावच्छेदकं इति प्राचीनैः अंगीकर्तव्यं नव। आम् अंगीकर्तव्यम्। आम् तदेव कर्तुं न शक्यते रेफ शब्दत्वस्य शक्ततावच्छेदकत्वं निर्वक्तुं न शक्यते कथं अन्यूनानतिरिक्त वृत्ति धर्म एव शक्तता अवच्छेदको भवति। प्रतियोगितावच्छेदका, नियोगितावच्छेदका, शक्यतावच्छेदका, शक्ततावच्छेदका, वाच्यतावच्छेदका, वच्छेदकः, वाचकतावच्छेदकः, अवच्छेदकः, अन्यूनानतिरिक्त वृत्तिधर्म एव अवच्छेदको भवति इति सिद्धान्तः खलु। तर्हि अधुना रसाभ्यामरोणः समान पदे इति सूत्र घटक रेफ शब्दे रेफ शब्दत्वम् अस्ति न वा? अस्ति। किन्तु रेफ लकारोभयनिष्ठ शक्यता निरूपित शक्तता रसाभ्यामरोणः इति सूत्र घटक रेफ शब्दे अस्ति? नास्ति। नास्ति चेत् शक्तता भाववती रेफ शब्दत्वं वृत्ति ही वृत्ति जातम नवा। जातम। तरी अधिक देशे अधिक देश वृत्तित्वं रेफ शब्द शब्दत्वस्य आगतम्। आम आम। अधुना ज्ञातम्। अतः अधुना रेफ शब्दत्वस्य शक्ततावच्छेदकत्वं वक्तुं न शक्यते। अवगतम्? आम महोदय। शक्तता इत्यस्य अर्थः भवति शक्तिः। कथं शक्त शब्दात् तस्य भावस्त्वतलौ इति सूत्रेण तल् प्रत्ययः। तर्हि प्रकृत्यर्थ प्रकारीभूतो अर्थः भाव प्रत्ययेन उच्यते इति नियमः। अत्र शक्त इत्यस्य अर्थः कः भवति उत्तम जी? शक्त्याश्रय। शक्त इत्यस्य अर्थः कः भवति? शक्त्याश्रय। शक्त्याश्रय वाचकता संबंधेन शक्त्याश्रय। शक्तिः पदेपि तिष्ठति अर्थेपि तिष्ठति। अर्थे वाच्यता संबंधेन शब्दे वाचकता संबंधेन शक्तिः तिष्ठति। तर्हि शक्त इत्यस्य अर्थः भवति वाचकता संबंधेन शक्त्याश्रयः। तर्हि शक्त्याश्रयः इत्यत्र प्रकारः कः वर्तते? विशेष्यं च किमस्ति? शक्तिः प्रकारः, विशेष्यं वर्तते आश्रयः, शक्त्याश्रयः, धनाश्रयः। इत्युक्ते किं विशेषणम् अस्ति, कः विशेष्यः वर्तते? किं महोदय? किमाश्रयः? घनाश्रयः। धनमिति आश्रयः। धनमिति विशेष्यः, आश्रयः विशेषणमस्ति। धनाश्रयः भो, विपरीतम् उच्यते राहुल जी। हाँ, धनमिति विशेष्यं खलु? आश्रयः विशेष्यः। हाँ, धनमिति विशेषणम्, धनाश्रयः, गुणाश्रयः। तर्हि गुणः विशेषणम्, आश्रयः विशेष्यः। तर्हि शक्त्याश्रयः इत्यत्र शक्तिः विशेषणं, प्रकारः आश्रयः विशेष्यं। तर्हि प्रकृत्यर्थ
प्रकारी भूतः अर्थः भाव प्रत्ययेन उच्यते। तरी अधुना तल प्रत्ययस्य प्रकृतिः का वर्तते? शक्त। प्रकृत्यर्थः शक्त्याश्रयः। तत्र प्रकारी भूतः अर्थः शक्तिः। सा शक्ति एव तल प्रत्ययेन उच्यते। अतः शक्तता इत्यस्य अर्थः शक्तिः। शक्तता इत्यस्य कः अर्थः? शक्तिः। तर्हि शक्तता वच्छेदक इत्यस्य अर्थः? उत्तम जी। आम् महोदय, शक्यतावच्छेदक शक्ततावच्छेदक इत्यस्य अर्थः शक्तता जातः आसीत्। शक्तता शब्दस्य कः अर्थः जातः आसीत्? शक्त्याश्रयः। शक्त शब्दस्य अर्थः शक्त्याश्रयः। शक्तता इत्यस्य अर्थः शक्तिः। वदतु, शक्तता इत्यस्य कः अर्थः? शक्तिः। तर्हि शक्ततावच्छेदक इत्यस्य कः अर्थः? शक्तित्वम्। शक्ति अवच्छेदकः। शक्तता अस्ति, अवच्छेदकः अस्ति। शक्तता इत्यस्य अर्थः शक्तिः। अवच्छेदक इत्यस्य अर्थः अवच्छेदकः। तर्हि शक्ततावच्छेदक इत्यस्य कः अर्थः? शक्ति अवच्छेदकः। शक्ति अशक्ति यत्र शक्तिः नास्ति शक्ततावच्छेदकमस्ति। तत्र शक्ततावच्छेदकसत्त्वे शक्त्यसत्त्वस्य वचनसहस्रेणापि प्रतिपादयितुं न शक्यते। शक्ततावच्छेदकमस्ति, शक्तिः नास्ति इति वचनसहस्रेणापि प्रतिपादयितुं न शक्यते। रसाभ्यां नूनः समानपदे इति सूत्रघटक रेफशब्दे रेफशब्दत्वरूपशक्ततावच्छेदकमस्ति, किन्तु रेफलकारुभयनिरूपिता शक्तिः न वर्तते इति वचनसहस्रेणापि प्रतिपादयितुं न शक्यते। यतोहि यदि शक्तिः नास्ति तर्हि कस्य अवच्छेदकः रेफशब्दत्वं स्यात्? व्याख्यानं कुर्वतः मनुष्यस्य मुखे जिह्वा नास्ति इति वचनसहस्रेणापि प्रतिपादयितुं शक्यते? नास्ति। अहं वदामि तदनन्तरं भवान् वदति भवतां मुखे जिह्वा नास्ति इति। बहुधा उच्यते तदापि, श्रुतिसहस्रेणापि उच्यते तदापि, व्याख्यानं कुर्वतः गणेश्वरस्य मुखे जिह्वा नास्ति इति वक्तुं शक्यते? न शक्यते। तर्हि रसाभ्याम् इति सूत्रघटक रेफशब्दे रेफशब्दत्वमस्ति, किन्तु रेफलकारोभयनिरूपिता शक्तिः नास्ति इति तु वक्तुं न शक्यते। यतोहि यदि शक्ति नास्ति तर्हि शक्ततावच्छेदकं रेफत्वं तत्र कथं स्यात्? यतोहि शक्ततावच्छेदक इत्यस्य अर्थः शक्ति अवच्छेदकः। शक्तिरेव नास्ति तर्हि कस्यावच्छेदकः रेफत्वं तत्र अस्ति? रेफत्वं वर्तते किन्तु रेफलकारुभयनिरूपिता शक्तिः नास्ति इति परस्परं विरुद्धं वर्तते। अतः रेफत्वस्य वर्तमानतादशायां रेफलकारुभयनिरूपिता शक्तिः नास्ति इति वचनसहस्रेणापि प्रतिपादयितुम् अशक्यत्वात् रेफत्वस्य
अधिकदेश वृत्तित्वाच्च रेफत्वस्य शक्यता शक्ततावच्छेदकत्वं भवति प्राचीनैः कल्पयितुं न शक्यते। अतः भवतान्नये रेफलकारोभय निरूपित शक्तेः अवच्छेदका कः इति प्रश्नस्य समाधानं दुर्वच एव। अवगतम्? आम् आम्। अतः उभय निरूपित अतः भवद्भिः अप्रत्यहारः अङ्गीकर्तुं न शक्यते इति प्राचीनानाम् उपरि नव्यैः आक्षिप्तम्। तदुपरि तस्य समाधानं प्राचीनैः उच्यते इति श्वः वक्ष्यामि। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकम् मनोरमो मार्थदेहं लघुशब्देन्दुशेखरं श्रीगुरुभ्यो नमः। अत्रैव विरमामि, पुनः श्वः। प्रश्नः अस्ति चेत् वदन्तु। प्रश्नः अस्ति भाष्य उक्तम लपरत्वं वक्ष्यामि तेनैव ज्ञायते यत् लपरत्वं तत् उरन्रपरः सूत्रे उरन्रपरः लपरश्च इति न्यासान्तरं कल्पनीयम् इति उक्तम्। तत्र मानं किमपि अस्ति वा? नाम वच भवदुक्तं वचपदस्य वचपदसारस्य इत्यस्य किं तात्पर्यं? किं वच परिभाषणे वच परिभाषणे धातु वर्तते। परिभाषणं यदि क्रियते, न्यासः इत्युक्ते किं? भाष्यकारस्य भाष्यकारः स्वयमेव न लिखति स्म खलु, शिष्यान् बोधयति स्म। तर्हि वच परिभाषणे अस्ति, परिभाषणं न क्रियते। तर्हि अधुना वचपद स्वारस्य भङ्गः भवति। हेलो, हाँ बोलिए बोलिए। यदि परिभाषणं न क्रियते तर्हि वाक्ये वचपदस्वारस्य भङ्गः भवति। एवं तो इसलिए हाँ उड़न रपरः लपरश्च ये कल्पनांतर करना पड़ता है। भाषण करने में ही भाष्यकार का तात्पर्य है। ठीक है गुरुजी। ठीक अस्तु स्थापयामः। ॐ यथाग्निर्दाहिका शक्ति रामकृष्णे सर्वविद्या स्वरूपान्ताम् सारदां प्रणमामि।